These 43 shlokas form Brahmagamanam, or the arrival of Brahma, which is the second sarga in the Balakanda, or the childhood section of the original Valmiki Ramayanam in Sanskrit. Here, shlokas 1 to 5 describe Valmiki's reverence for Narada and his departure to the heavens. Valmiki then visits the banks of the river Tamasa with his disciple Bharadwaja. In shlokas 6 to 15, Valmiki witnesses a hunter killing one of a pair of crauncha birds, which deeply moves him. In his sorrow, he spontaneously composes a verse which becomes spiritual and forms a shloka. Shlokas 16 to 31 narrate Brahma's arrival. He encourages Valmiki to compose the story of Rama in this poetic format, blessing him to do so. Shlokas 32 to 43 conclude with Brahma's assurance of the eternal nature of the Ramayana and Valmiki's resolve to compose the epic as instructed. Before going into the chant, if you wish to support our efforts at the Sanskrit channel, please consider making one-time contributions or taking up monthly memberships which come with exclusive benefits. If you have the skill, time and commitment, you can also join our team to work with us on our projects. Please check the links to all of this in the description and in the pinned comment. Make sure that you like this video, subscribe to our channel and share this widely with everyone. Thank you so much for your support. Let us now chant Valmiki Ramayanam. अथ श्रीमद्वाल्मीकीय रामायणे बालकाण्डे ब्रह्मागमनं नाम द्वितीयः सर्गः। नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिं। यथावत् पूजितस्तेन देवर्षिर्नारदस्तदा आपृष्ट्वैवाभ्यनुज्ञातः स जगाम विहायसं। समुहूर्तं गते तस्मिन् देवलोकं मुनिस्तदा जगाम तमसातीरं जाह्नव्यास्त्वविदूरतः। स तु तीरं समासाद्य तमसायामुनिस्तदा शिष्यमाह स्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम्। अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। न्यस्यताङ्कलशस्तात दीयतां वल्कलं मम। इदमेवावगाहिष्ये तमसातीर्थमुत्तमम्। एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायच्छत मुनेस्तस्य वल्कलन्नियतो गुरोः। स शिष्यहस्तादादाय वल्कलन्नियतेन्द्रियः विचचारः पश्यन्स्तत् सर्वतो विपुलं वनम्। तस्याभ्यासे तु मिथुनं चरन्तमनपायिनं ददर्श भगवांस्तत्र क्रौञ्चयोश्चारुनिःस्वनम्। तस्मात्तु मिथुनादेकं पुमान् सम्पापनिश्चयः। जघानवैरनिलयो निषादस्तस्य पश्यतः तं शोणितपरीताङ्गं चेष्टमानं महीतले। भार्या तु निहतं दृष्ट्वा रुरावकरुणाङ्गिरम्। वियुक्ता पतिना तेन द्विजेन सहचारिणा ताम्रशीर्षेण मत्तेन पत्रिणा सहितेन वै। तथाविधं द्विजं दृष्ट्वा
निषादेन निपातितं ऋषेर्धर्मात्मनस्तस्य कारुण्यं समपद्यत ततः करुणवेदित्वादधर्मोऽयमिति द्विजः निशाम्य रुदतीं क्रौञ्चीमिदं वचनमब्रवीत् मा निषादप्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकमवधिः काममोहितं तस्यैवं ब्रुवतश्चिन्ता बभूव हृदि वीक्षतः शोकार्तेनास्य शकुने किमिदं व्याहृतं मया चिन्तयन् स महाप्राज्ञश्चकारमतिमान् शिष्यं चैवाब्रवीद्वाक्यमिदं स मुनिपुङ्गवः पादबद्धोऽक्षरसमस्तन्त्रीलयसमन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा शिष्यस्तु तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमम् प्रतिजग्राह संहृष्टस्तस्य तुष्टो भवद्गुरुः सोऽभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथा विधि तमेव चिन्तयन्नर्थमुपावर्तत वै मुनिः भरद्वाजस्ततः शिष्यो विनीतश्रुतवान् गुरोः कलशं पूर्णमादाय पृष्ठतोऽनुजगामः सप्रविश्याश्रमपदं शिष्येण सह धर्मवित् उपाविष्टः कथाश्चान्याश्चकारध्यानमास्थितः आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवम् वाल्मीकिरथ तं दृष्ट्वा सहसोत्थाय वाग्यतः प्राञ्जलिः प्रयतो भूत्वा तस्थौ परमविस्मितः पूजयामास तं देवं पाद्यार्घ्यासनवन्दनैः प्रणम्य विधिवच्चैनं पृष्ट्वा चैव निरामयम् अथोपविश्य भगवानासने परमार्चिते वाल्मीकये च ऋषये सन्दिदेशासनं ततः ब्रह्मणा समनुज्ञातः सोऽप्युपाविशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यत्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नेव पुनः क्रौञ्चीमुपश्लोकमिमं जगौ पुनरन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन्मुनिपुङ्गवम् श्लोक एवास्त्वयं बद्धो नात्र कार्या विचारणा मच्छन्दादेव ते ब्रह्मन् प्रवृत्तेयं सरस्वती रामस्य चरितं कृत्स्नं कुरु त्वमृषिसत्तम धर्मात्मनो भगवतो
लोके रामस्य धीमतः वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतं रहस्यञ्च प्रकाशञ्च यद्वृत्तं तस्य धीमतः रामस्य सह सौमित्रे राक्षसानां च सर्वशः वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वा रहः तच्चाप्यविदितं सर्वं विदितं ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायणकथा लोकेषु प्रचरिष्यति यावद् रामस्य च कथा त्वत्कृता प्रचरिष्यति तावदूर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत ततः स शिष्यो भगवान् मुनिर्विस्मयमाययौ तस्य शिष्यास्ततः सर्वे जगुश्लोकमिमं पुनः मुहुर्मुहुः प्रीयमाणा प्राहुश्च भृशविस्मिताः समाक्षरैश्चतुर्भिर्यः पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद्भूयः शोकश्लोकत्वमागतः तस्य बुद्धिरियञ्जाता वाल्मीकेर्भावितात्मनः कृत्स्नं रामायणं काव्यमीदृशैः करवाण्यहम् उदारवृत्तार्थपदैर्मनोरमैस्तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करं काव्यमुदारदर्शनः तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधन्निशामयध्वम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे ब्रह्मागमनं नाम द्वितीयः सर्गः।